श्रवसः सर्ववेदसं ददौ तस्य नचिकेता नाम पुत्र आसा तं कुमारं सन्तं दक्षिणासु नीयमाना सुश्रद्धा विवेशा सोमन्यता पीतोदका जग्धतृणा दुग्धदोहा निरिन्द्रियाः अनन्दा नाम ते लोकाः तान् स गच्छति ता ददते सहोवाच पितरं तत कस्मै मां यास्यसीति द्वितीयं तृतीयं तं होवाच मृत्यवे त्वा ददामीति बहूनामेमि प्रथमः बहूनामेमि मध्यमः किं स्विद्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिवाजायते पुनः वैश्वानरः प्रविशत्यतिथिर्ब्राह्मणो गृहान् तस्यैतां शान्तिं कुर्वन्ति हरवैवस्वतोदकम् आशाप्रतीक्षे सङ्गतं सूनृताञ्च इष्टापूर्ते पुत्रपशूंश्च सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसः यस्यानश्नन् वसति ब्राह्मणो गृहे तिस्रो रात्रिर्यदवात्सिर्गृहे मेनश्नन् ब्रह्मन्नतिथिर्नमस्यः नमस्तेऽस्तु ब्रह्मन् स्वस्ति मेऽस्तु तस्मात् प्रतीत्रीन् वरान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्याद्वीतमन्युर्गौतमो माभिमृत्यो त्वत्प्रसृष्टं माभिवदेत् प्रतीता एतत्त्रयाणां प्रथमं वरं वृणे शान्तसङ्कल्पः सुमना यथा स्याद्वीतमन्युर्गौतमो माभिमृत्यो त्वत्प्रसृष्टं माभिवदेत् प्रतीता एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्ताद्भविता प्रतीता ओद्दालगिरारुणिर्मत्प्रसृष्टः सुखगं रात्रिश्चैतावीतमन्युस्त्वां ददृशिवान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोके न भयं किञ्चनास्ति न तत्र त्वं न जरया बिभेति उभेतीर्त्वा अशनाया पिपासे शोकातिगो मोदते स्वर्गलोके सत्त्वमग्निं स्वर्ग्यमध्येषि मृत्यो प्रब्रूहितगुं शब्दधानाय मह्यम् स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण प्रते ब्रवीमि तदु मे निबोध स्वर्ग्यमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठां विद्धि त्वमेतन्निहितं गुहायाम् लोकादिमग्निं तमुवाच तस्मै या इष्टकायावतीर्वा यथा वा स चापि तत्प्रत्यवदत्यथोक्तमथास्य मृत्युः पुनराहतुष्टः तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निसृङ्काञ्चे मामनेकरूपां गृहाणा त्रिनाचिकेतस्त्रिभिरेत्यसन्धिं त्रिकर्मकृत्तरति जन्म मृत्यु ब्रह्मजज्ञं देवमीड्यं विदित्वा
पुनरत्यन्तमेति त्रिनाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वां शृणुते नाचिकेतम् समृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके यो वा एतां ब्रह्मजज्ञात्मभूतां चितिं विदित्वा चिनुते नाचिकेतम् स एव भूत्वा ब्रह्मजज्ञात्मभूतः करोति तद्येन पुनर्न जायते एष तेऽग्निर्नचिकेतस्वर्ग्यो यमप्रणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्षन्ति जनासः तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येकेनायमस्तीति चैके एतद्विद्यामनुशिष्टस्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा न हि सुज्ञेयमणुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीरतिमासृजैनम् देवैरत्रापि विचिकित्सितं किल त्वञ्च मृत्यो यन्न सुज्ञेयमात्थ भक्ता चास्य त्वादृङ्गन्यो न लभ्यो नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्तिहिरण्यवश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीव शरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि ये ये कामा दुर्लभामर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व इमा रामाः सरथाः सतूर्या न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः स्वभावामर्त्यस्य यदन्तकैतत्सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते न वित्तेन दर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्त्वा जीविष्यामो यावदीशिष्यसि त्वं वरस्तु मे वरणीयः स एव अजीर्यताममृतानामुपेत्याजीर्यन्मर्त्यः तदा स प्रजानन् अभिध्यायन्वर्णरतिप्रमोदानतिदीर्घे जीविते को रमेत यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्साम्पराये महति ब्रूहि नस्तत् योऽयं वरो गूढमनुप्रविष्टो नान्यं तस्मान्नचिकेता वृणीते इति कठोपनिषदि प्रथमा वल्ली।